कटाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम् अकिञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः। वन्दे वन्दारु मन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्दूरानानम् दिग्गस्तिभिः कनककुम्भमुखावसृष्टा सर्वाहिनी विमलचारुजलाप्लुताङ्गीं प्रातर्नमामि जगतां जननीम् अशेषलोकादिनादगृहिणीम् अमृताब्धिपुत्रीम् अंगं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अंगीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागर संभवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदर सहोदरमिन्दिरायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गसयाङ्गनायाः। कालाम्बुदालिललितोरसिकैटभारेः धाराधरे स्फुरति या तटिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः। बाह्वन्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यबाजि मधुमादिनि मन्मदेन मय्यापते तदिह मन्दरमीक्षणार्धम् मन्दालसञ्चमकरालय कन्यकायाः। दद्याधयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्ग शिशौ विषन्नै दुष्कर्म कर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयाद्रदृष्टा त्रिविष्टपदं सुलभं भजन्ते दृष्टिः प्रहुष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृशिष्ट मम पुष्कर विष्टरायाः। गीर्देवदेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिः प्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै रत्यै नमोऽस्तु रमणीय गुणार्णवायै शक्त्यै नमोऽस्तु शतपत्र निकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीक निभाननायै नमोऽस्तु दुग्धोदधि जन्मभूम्यै नमोऽस्तु सोमामृत सोदरायै नमोऽस्तु नारायण वल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शार्जायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राजनान निरतानि सरोरुहाक्षि
तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनि संकलयन्तु नान्ये यत्कटाक्षसमुपासना विधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसै त्वां मुरारि हृदयेश्वरीं भजे सरसिजनयने सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं दिग्गस्तिभिः कनककुम्भमुखावसृष्टा सर्वाहिनी विमलचारुजलाप्लुताङ्गीं प्रातर्नमामि जगतां जननीम् अशेषलोकाधिनाथगृहिणीम् अमृताब्धिपुत्रीं स्तुवन्ति ये स्तुतिभिरमूभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणादिका गुरुतरभाग्यभाजिनो भवन्ति ते भुवि बुधभावितांशयाः।